ನಮಸ್ಕಾರ ಬಂಧುಗಳೇ, ಪದ್ಮಾವತಿ ಮಾತೆಯನ್ನು ಶ್ರೀ ಲಕ್ಷ್ಮೀ ಮಾತೆಯ ರೂಪ ಎಂದು ಪರಿಗಣಿಸಲಾಗುತ್ತದೆ. ಇಂದು ಮಾಘ ಮಾಸದ ಕೊನೆಯ ಮಂಗಳವಾರ. ಈ ಮಂಗಳವಾರದ ವಿಶೇಷತೆ ಅಂದರೆ ಇವತ್ತು ಶ್ರವಣ ನಕ್ಷತ್ರ ಮಂಗಳವಾರದ ದಿನ ಬಂದಿದೆ. ಇಂದು ನಾವು ಶಕ್ತಿಶಾಲಿ ಲಕ್ಷ್ಮೀ ಪದ್ಮಾವತಿ ಮಂತ್ರವನ್ನು ಪಾರಾಯಣ ಮಾಡಿದ್ದೇವೆ. ಈ ಮಂತ್ರವನ್ನು ಇಂದು ಬೆಳಿಗ್ಗೆ ಹಾಗೂ ಸಂಜೆ ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿದರೆ 5 ಪಟ್ಟು ಅಧಿಕ ಫಲ ಸಿಗುತ್ತದೆ. ಸರ್ವ ಪಾಪ ಪರಿಹಾರವಾಗುತ್ತದೆ, ಭಯ ಅಪಹರಣವಾಗುತ್ತದೆ, ಅಂದರೆ ಭಯ ನಾಶವಾಗುತ್ತದೆ ಮತ್ತು ಅಷ್ಟೈಶ್ವರ್ಯ ದೊರೆಯುತ್ತದೆ. ನೀವೇ ಈ ಮಂತ್ರವನ್ನು ಇಂದು ಪಾರಾಯಣ ಮಾಡಿದರೆ ಉತ್ತಮ. ಕಾರಣಾಂತರಗಳಿಂದ ಮಂತ್ರ ಪಾರಾಯಣ ಮಾಡಲು ಸಾಧ್ಯವಾಗದಿದ್ದರೆ ಈ ಮಂತ್ರವನ್ನು ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ ಶ್ರವಣ ಮಾಡಿ. ಇಂದಿನ ಮನೆಮದ್ದು ಹೀಗಿದೆ. ಕೆಲವರಿಗೆ ಹೆಚ್ಚು ಬೆವರುವ ಸಮಸ್ಯೆ ಇರುತ್ತದೆ. ಅಂಥವರು ಬೋರೆ ಹಣ್ಣಿನ ಎಲೆಗಳನ್ನು ತೆಗೆದುಕೊಂಡು ಅವುಗಳನ್ನು ತೊಳೆದು ಕಟ್ ಮಾಡಿ ಮಿಕ್ಸಿಯಲ್ಲಿ ಹಾಕಿ ಪೇಸ್ಟನ್ನು ತಯಾರಿಸಿಕೊಳ್ಳಿ. ಅಥವಾ ಎಲೆಗಳನ್ನು ಜಜ್ಜಿ ಸ್ವಲ್ಪ ನೀರು ಹಾಕಿ ಪೇಸ್ಟನ್ನು ತಯಾರಿಸಿಕೊಳ್ಳಿ. ಈ ಪೇಸ್ಟನ್ನು ಹೆಚ್ಚು ಬೆವರುವ ಜಾಗಕ್ಕೆ ಹಚ್ಚಿಕೊಳ್ಳಿ. ಹೀಗೆ ವಾರಕ್ಕೆ 2 ಅಥವಾ 3 ಬಾರಿ ಮಾಡಿದರೆ ಹೆಚ್ಚು ಬೆವರುವ ಸಮಸ್ಯೆ ನಿವಾರಣೆಯಾಗುತ್ತದೆ. ಬಂಧುಗಳೇ, ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರದ ಬೆಲ್ ಬಟನ್ ಒತ್ತಿ ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ನೀವು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿದರೆ ನಮಗೂ ಇನ್ನೂ ಹೆಚ್ಚು ವಿಡಿಯೋ ಮಾಡಲು ಸ್ಫೂರ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ನಿಮಗೂ ನಮ್ಮ ಹೊಸ ವಿಡಿಯೋ ಅಪ್ಲೋಡ್ ಆದ ತಕ್ಷಣವೇ ಸಿಗುತ್ತದೆ. ಮಂತ್ರಶ್ರವಣ ಮಾಡುವಾಗ "ಕಾಪಾಡಿ ಪದ್ಮಾವತಿ ಮಾತೆ" ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಬಂಧುಗಳೇ, ಮಂತ್ರ ಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ. सर्वहृद्दहरावासे सर्वपापभयापहे अष्टैश्वर्यप्रदे लक्ष्मी पद्मावती नमोऽस्तु ते। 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 सर्वहृद्दहरावासे। सर्वपापभयापहे। अष्टैश्वर्यप्रदे लक्ष्मी पद्मावती नमोऽस्तु ते। सर्वहृद्दहरावासे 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 सर्वपापभयापहे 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 अष्टैश्वर्यप्रदे लक्ष्मी पद्मावती नमोऽस्तु ते। सर्वहृद्दहरावासे सर्वपापभयापहे। अष्टैश्वर्यप्रदे लक्ष्मी पद्मावती नमोऽस्तु ते। सर्वहृद्दहरावासे सर्वपापभयापहे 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 अष्टैश्वर्यप्रदे लक्ष्मी पद्मावती नमोऽस्तु ते।